प्रार्थनाश्लोकं कोऽपि वदति वा? आम्, अहं वदामि। वक्रतुण्ड महाकाय सूर्यकोटि समप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। सरस्वती नमस्तुभ्यं वरदे कामरूपिणि विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरुः साक्षात् परब्रह्म तस्मै श्री गुरवे नमः। ओम सहना भवतु सहनो भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ओम शांति शांति शांति। नमो गुरुभ्यो नमः। हरि ओम्। धन्यवादः भगिनी। धन्यवादः। अस्तु, आरम्भं कुर्मः। अद्य धातुः कथं सिद्ध्यति इति पश्यामः। गतसप्ताहे सर्वे पृष्टवन्तः कथं सिद्ध्यति इति। धातवः द्विविधा अस्ति, अजन्तदातवः, हलन्तदातवः। अजन्तदातवः इत्युक्ते किम्? तत्र धातोः अन्ते स्वरः भवति। उदाहरणं डि, अत्र इकारः अस्ति अन्ते। नी, अत्र ईकारः अस्ति। श्रु, उकारः। भू, ऊकारः। कृ, ऋकारः। अत्र प्रतिध्वनिः श्रूयते, म्यूट् करोति वा? अहं न जानामि, रोहिणी भगिनी वा, नो चेत् अत्र। धन्यवादः। कृ, तत्र ऋकारः अस्ति। तृ, अत्र ऋकारः अस्ति अन्ते। सो अन्तिमवर्णस्य इकारः वा ईकारः वा उकारः वा ऊकारः वा ऋकारः वा ऋकारः वा वृद्धिः भवति। मुख्यविषयः तत्र किं भवति? अत्र वृद्धिः भवति। अग्रिम स्लैड् मध्ये उदाहरणम् अस्ति, तद् दृष्ट्वा स्पष्टं भविष्यति। अतः इदानीं चिन्ता मास्तु, केवलं जानन्तु अत्र धातोः अन्ते स्वरः भवति, तेषां वृद्धिः भवति। हलन्तदातवः, धातोः अन्ते व्यञ्जनं भवति। पट्, अत्र टकारः अस्ति। लिक्, अत्र ककारः अस्ति अन्ते। बुद्, तत्र धकारः अस्ति। दृश्, तत्र शकारः अस्ति अन्ते, व्यञ्जनम् अस्ति। अत्र उपधावर्णः अकारः अस्ति चेत् किं भवति? अत्र उपधावर्णः पट् इति धातु स्वीकुर्मः। धातुम् अत्र पट् इति अस्ति, तस्य उपधावर्णः अकारः। उपधावर्णः इत्युक्ते अन्तिमवर्णात् पूर्वं यः वर्णः अस्ति सः एव उपधावर्णः। अत्र इप् अ इट् टकारः अस्ति, अत्र अकारः उपधावर्णः, सः अकारः आ इति भवति। अतः पट् पाट् इति भवति। निच् प्रत्ययः योजयित्वा पाटि। तदनन्तरं यदि उपधावर्णः इकारः वा उकारः वा ऋकारः वा भवति तर्हि गुणः भवति। केवलं ह्रस्व इकारः, ह्रस्व उकारः, ह्रस्व ऋकारः, एतेषु किं भवति? एतेषां गुणः भवति। अत्र ई स्थाने ए भवति, उ स्थाने ओ भवति, ऋ स्थाने अर् भवति। अन्ये स्वराः इत्युक्ते दीर्घ आकारः, दीर्घ ईकारः, दीर्घ ऊकारः, तत्र किमपि परिवर्तनं न भवति।
अत्र गुणः भवति इति कारणेन किं भवति? अत्र लिक् लि ले इति भवति, ई स्थाने ये, बुद् बोधि इति भवति, भू स्थाने बो, उ स्थाने वो अस्ति इति कारणेन बु बो इति भवति। दृश् दर्शी, अत्र ऋकारस्थाने अर् आदेशः भवति, अतः दर्शी इति भवति निच् प्रत्ययः योजयित्वा। आकारः ईकारः ऊकारः किमपि परिवर्तनं न भवति, अतः खाद् खादि इति भवति, क्रीड् क्रीडि इति भवति निच् प्रत्ययः योजयित्वा, कूज् कूजि इति भवति, तत्र किमपि परिवर्तनं न भवति। उदाहरणानि पश्यामः। अत्र विशेषनियमाः गतसप्ताहे अपि वयं दृष्टवन्तः। आकारान्तः धातु अस्ति चेत् तत्र पकारस्य आगमः भवति, अतः दा इति धातुः निच् प्रत्ययः योजयित्वा अत्र पकारस्य आगमः अपि भवति इति कारणेन दापि इति भवति, न्या न्यापि इति भवति। यदा धातोः मूलरूपस्य अन्ते ए ऐ ओ औ आगच्छति चेत् तत्र तस्य स्थाने आ भवति, यथा द्यै द्या, निच् प्रत्ययः योजयित्वा पकारस्य आगमः अपि भवति इति कारणेन द्यापि इति भवति। तादृशं त्रै त्रा, अत्र आकारः अस्ति, अतः पकारस्य आगमः भवति, निच् प्रत्ययः योजयित्वा त्रापि इति भवति। उपधावर्णः सर्वदा अकारस्य आकारः इति न भवति। कुत्र कुत्र? गम्, तत्र गमि, अत्र गामि इति न भवति। तादृशमेव नम् नमि, भ्रम् भ्रमि, रम् रमि। यत्र धातुषु अकारोत्तरः संयोगः भवति, संयोगः इत्युक्ते आवर्णात् परे संयुक्तवर्णः, तत्रापि अकारः आकारः इति न भवति। उपधावर्णः अकारः एव नास्ति किल, उपधावर्णः अत्र किम् अस्ति? अत्र उपधावर्णः किम् अस्ति? वन्द् इति धातुः अकारः एव नास्ति, अतः अत्र न भविष्यति एव, अतः वन्द् वन्दि। तादृशमेव लम्ब्, तत्रापि उपधावर्णः मकारः एव अस्ति, अकारः न। कम्प्, तत्रापि तादृशमेव, अतः एतेषु वर्णेषु संयोगः वर्णः अस्ति इति कारणेन, अकारः नास्ति इति कारणेन अकारः आकारः इति न भवति। किमपि संशयः अस्ति वा? ये सर्वे वयं पूर्वसप्ताहे दृष्टवन्तः। वदतु भगिनि। पूर्वं प्रथमं स्लैड् एकवारं, एकनिमिषम्, एकवारं वदति वा? अजन्तदातवः भगिनि? अहं विलम्बेन आगतवती अतः। अस्तु अस्तु। अत्र दातवः द्विविधा अस्ति, अजन्तदातवः, हलन्तदातवः। अजन्तदातवः इत्युक्ते किं? धातोः अन्ते स्वरः भवति। अत्र डी नी अन्ते किम् अस्ति? अत्र इकारः अस्ति, इड् प्लस् इ डि, इन् प्लस् इ नी, अत्र अन्ते स्वरः अस्ति। तादृशमेव श्रु, उकारः अस्ति अन्ते, भू ऊकारः अस्ति, कृ ऋकारः अस्ति, तृ ऋकारः अस्ति। अन्तिमवर्णः इकारः ईकारः वा, उकारः ऊकारः वा, ऋकारः ऋकारः वा, तेषां वृद्धिः भवति। वृद्धिः इत्युक्ते किम् इति उदाहरणं दृष्ट्वा स्पष्टं भविष्यति, अतः चिन्ता मास्तु, जानन्तु एतेषां वृद्धिः भवति। इकारः ईकारः अन्ते वृद्धिः भवति। हलन्तदातवः इत्युक्ते धातोः अन्ते व्यञ्जनं भवति। उदाहरणं पट्, अत्र टकारः अस्ति, लिक् ककारः अस्ति, बुध् धकारः अस्ति, दृश् शकारः अस्ति, अतः
हलन्तदातवः ये सर्वे। तत्र किं भवति? तत्र उपधावर्णः अकारः अस्ति चेत् आकारः इति भवति। अतः पट् निच् प्रत्ययः योजयित्वा पाटी इति भवति। प पा इति भवति। तदनन्तरं निच् प्रत्ययः योजयित्वा पाटी। अत्र उपधावर्णः इकारः वा उकारः वा ऋकारः वा भवति चेत् तत्र गुणः भवति, तेषां गुणः भवति। ई स्थाने ये आगमिष्यति। अतः एव लिक् लि ले इति भवति। निच् प्रत्ययः योजयित्वा लेकि। उ ओ इति भवति। बुद् बु बो इति भवति। अतः तत्र निच् प्रत्ययः योजयित्वा बोधि। तादृशं ऋकारः। ऋ स्थाने अर् आदेशः भवति। अतः दृश् दर्श इति भवति। निच् प्रत्ययः योजयित्वा दर्शी इति भवति। अत्र अन्ये स्वराः इत्युक्ते आ ई उ एतेषु किमपि परिवर्तनं न भवति। काद् काद् इति एव भवति। निच् प्रत्ययः योजयित्वा कादि। क्रीड् क्रीड् इति एव भवति। निच् प्रत्ययः योजयित्वा क्रीडि। कूज् कूज् इति एव भवति। निच् प्रत्ययः योजयित्वा कूजि। स्पष्टं वा भगिनि? अस्तु। ये सर्वे वयं दृष्टवन्तः। किमपि संशयः अस्ति वा? अत्र फार्मुला अस्ति धातुः योगः निच् प्रत्ययः निजन्तधातुः इति। अत्र डि धातुः स्वीकुर्मः अजन्तदातवः। अत्र डि योगः निच् प्रत्ययः इ। अत्र डि इत्युक्ते किं? डकारः योगः इ। तदनन्तरं निच् प्रत्ययः इ आगच्छति। अत्र इ स्थाने ये क्षम्यताम् ऐ आगमिष्यति। अजन्तदातवः इत्युक्ते वृद्धिः भवति। अतः इ स्थाने ऐ भविष्यति। इ स्थाने ऐ। तदनन्तरं निच् प्रत्ययः। इदानीं किं भवति? अत्र ऐ अस्ति इ अस्ति, सन्धिकार्यं भवति। एचोयवायावः इत्यनेन अत्र ऐ स्थाने आय् इति आदेशः भवति। अतः डाय् योगः इ डायि डायि इत्येव निजन्त लट्रूपम्। अत्र किम् अस्ति? डि अस्ति। डि इत्युक्ते डकारः योगः इ अस्ति, अन्ते इ अस्ति, धातोः अन्ते इ अस्ति इति कारणेन तस्य वृद्धिः भवति। अतः इ स्थाने ऐ आदेशः भवति। अत्र ऐ योगः निच् प्रत्ययः इ अस्ति किल, तत्र किं भवति? सन्धिकार्यं भवति। अतः ऐ स्थाने आय् आदेशः भवति। एचोयवायावः इत्यनेन ऐ स्थाने आय् आदेशः भवति। तदनन्तरं डाय् योगः निच् प्रत्ययः इ डायि। अत्र किञ्चित् वयं सिम्प्लिफै कुर्मः। अत्र डि अस्ति योगः इ। अत्र डकारः इ अस्ति। इकारः वा ईकारः वा अन्ते भवति चेत् तेषां स्थाने डायरेक्ट् सब्स्टिट्यूशन् कुर्वन्तु आ इति। सिम्प्लि वी आर् जस्ट् स्किपिङ्ग् ओन्ली one step in the middle. मध्ये एकमेव सोपानं विहाय वयं डायरेक्ट् सब्स्टिट्यूशन् कुर्मः अत्र। अतः इड् इ आर् ईकारः अस्ति चेत् तत्र आ इति स्थापनीयम्। अतः इ स्थाने आय् डायि। स्पष्टं वा? अत्र किं कुर्मः? अत्र इ स्थाने ऐ भवति, तदनन्तरम् आ इति। अत्र एतदेव सोपानं विहाय वयं डायरेक्ट् सब्स्टिट्यूशन् कुर्मः चेत् सरलः भवति। अतः स्पष्टम्। अस्तु अस्तु, धन्यवादः भगिनि। अस्तु, इदानीं वयं निजन्तधातुः प्राप्तवन्तः। अत्र डाय्
अत्र निच् प्रत्ययः इ अस्ति, तदनन्तरं विकरणप्रत्ययः अकारः, तिङ् प्रत्ययः ति। अत्र गुणः भवति, निजन्तधातु प्राप्य किं भवति, गुणः भवति। अत्र इ स्थाने ए आदेशः भवति, अनन्तरं एचोयवायावः इत्यनेन अत्र एकारः अस्ति, अनन्तरम् अकारः अस्ति, अतः ऐ इति आदेशः भवति। अतः डाय् ऐ अति डाययति। एतदपि किञ्चित् सरलं कुर्मः। वयं जानीमः किं डि इत्युक्ते डाय् इत्येव निजन्तधातुः। तत्र केवलं डाय् स्वीकुर्वन्तु, इकारः अकारः ति त्रयाभिः स्थाने किं कुर्मः, अयति एव स्थापनीयम्। अतः डाययति। एतानि सोपानि न आवश्यकं, केवलं डा इति स्वीकृत्य, डि इत्युक्ते डायि निजन्तधातुः, तत्र डाय् योगः अयति। किमर्थम् अयति भवति, अत्र इ इति निच् प्रत्ययः, आ इति विकरणप्रत्ययः, ति इति तिङ् प्रत्ययः, इ स्थाने ए इति आदेशः भवति, गुणः भवति। किमर्थम् अत्र गुणः भवति चेत् तत्र सूत्रम् अस्ति, अतः तत्र गुणः भवति। अतः इ स्थाने एकारः इति आदेशः भवति। तदनन्तरं ये अकारः अस्ति तत्रापि सन्धिकार्यमेव भवति। एचोयवायावः इत्यनेन ए स्थाने ऐ आदेशः भवति। ऐ अकारः ति योजयित्वा अयति इति भवति। अतः निजन्तधातुः स्वीकृत्य किं करणीयं, डा योगः अयति इति कुर्वन्ति चेत् डाययति, सरलं भवति। एकमपि उदाहरणं पश्यामः। पूर्वं वयं डि स्वीकृतवन्तः, ह्रस्व इकारः अस्ति अन्ते। अत्र नी, अत्र ईकारः अस्ति। इकारः वा ईकारः वा चिन्ता मास्तु, तत्र आ एव स्थापनीयम्। अतः नकारः ई स्थाने आ इति भवति। यथा अत्र ई स्थाने आ इति भवति, तादृशम् ई स्थाने अपि आ इति भवति। अतः नायि इति नूतन निजन्तधातुः। तत्रापि किं करणीयं, कोऽपि प्रयत्नं करोति वा, किं भवति अत्र, अयति इति स्थापनीयं, नायीयति, नायीयति, देन् सन्धिकार्यं, नो सन्धिकार्यं, नायि अयति, सो योगः अयति, नायि योगः अयति, ई प्लस आ विल बी अयादेशः। No, let us do the simplified version. Okay. अत्र एतद् फार्मुला उपयोगं कृत्वा वदतु भगिनि। नायि अयति, सो नाययति। सम्यक्। नायोगः अयति, नाययति। तत्र नायि इति नूतनधातुः, तत्र नाय्, तदनन्तरं योगः अयति, नाययति। सम्यक्, धन्यवादः भगिनि। स्पष्टं वा, किमपि संशयः अस्ति वा? अतः ईकारः अन्ते भवति चेत् तस्य स्थाने आ इति स्थापयतु। तदनन्तरं निच् प्रत्ययः योजयित्वा नूतनधातुः प्राप्नुवन्ति। सो बुद्ध इति धातोः अग्रिम स्लैड् अस्ति। अत्र श्रु धातुः अस्ति। तत्र इष् इर् उकारः अस्ति। अन्ते उकारः अस्ति इति कारणेन वृद्धिः भवति। अतः उ स्थाने औ। अत्र एचोयवायावः इत्यनेन आव् इति भवति।
अव्योगः इ सन्धिकार्यं भवति एचोयवायावः इत्यनेन अत्र आव् इति भवति। औ स्थाने आव् इति आदेशः भवति। अतः श्राव् योगः इ श्रावि श्रावि इति निजन्तधातुः। तत्रापि तादृशमेव श्राव् योगः इ योगः अयोगः ति गुणः भवति, तदनन्तरम् एचोयवायावः भवति, तदनन्तरं श्रावयति। तत्रापि वयं सरलं कुर्मः। अतः श्रु अत्र उ स्थाने किं भवति? अत्र इकारः ईकारः स्थाने आ इति भवति किल, तादृशम् उकारः ऊकारः स्थाने किं भवति? आव श्राव आव् आव् इति आदेशः आव् इति आदेशः भवति। अतः श्रावि। तत्र किं भवति? अनन्तरं लट् रूपं किं भवति? श्राव अधिकम् अयति श्राव् योगः अयति श्रावयति। श्रावयति। अतः इकारः ईकारः अस्ति चेत् आय् स्थापनीयम्, उकारः ऊकारः अस्ति चेत् आव् इति स्थापनीयम्। ऋकारः ऋकारः भवति चेत् किं भवति? किं स्थापनीयम्? ऊहं कर्तुं शक्नुवन्ति वा? आर् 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 वृद्धिः एव भवति। अतः आर् इत्येव भवति। इकारः ईकारः चेत् आय्, उकारः ऊकारः अस्ति चेत् आव्, ऋकारः ऋकारः अस्ति चेत् एकनिमिषम्, तत्र यथा ऊ स्थाने आव् भवति तादृशम् ऊकारः स्थाने अपि आव् एव भवति। अतः भू धातुः तत्र बकारः ऊकारः, तदनन्तरम् ऊ स्थाने आव् इति आदेशः भवति। अतः भावि भूभावि। तदनन्तरं किं भवति? भाव प्लस आयति भावयति। भाव योगः आयति भावयति इति लट् रूपम्। रुकु भगिनी, गतसप्ताहे उक्तवती किल भवती, रघुरामं भावयामि भावयामि रघुरामम्। अत्र भू धातुः भ्वादिगणस्य धातुः न, अत्र निजन्तरूपं नास्ति। अत्र दशमगणस्य धातुः भू इति अस्ति। इत्युक्ते चिन्तयामि इति अर्थः। एकनिमिषम्। धन्यवादः भगिनी। चिन्ता मास्तु भगिनी। अत्र अष्टाध्यायी गत्वा अत्र दृश्यते वा स्क्रीन्? अष्टाध्यायी स्क्रीन् अष्टाध्यायी न दृश्यते महोदय। ओ अहम् एकनिमिषम्। अत्र भू धातुः इत्युक्ते चिन्तयामि इति अर्थः। दशमगणे अस्ति इति कारणात् अय अपि भवति। अय इति। ओके, आम्, एकनिमिषम्। अत्र अष्टाध्यायी गत्वा पश्यन्ति चेत् शेर् करोमि। इदानीं दृश्यते वा? आम्, इदानीं महोदय। अत्र भू धातु इति टैप् कुर्वन्ति चेत् किञ्चित् नेट्वर्क् मम सम्यक् नास्ति। अत्र भू धातुः सूत्रपाठे अपि अस्ति, धातुपाठः नास्ति। एकनिमिषम्। भू धातुः इति
अत्र भू धातु इत्युक्ते अत्र भ्वादिगणे अपि अस्ति चुरादिगणे अपि अस्ति। चुरादिगणे तस्य अर्थः चिन्तयति इति अर्थः। अतः तस्य रूपं तत्र लट्लकाररूपं भावयामि इति अस्ति। क्षम्यताम्, अत्र तस्य लट्लकाररूपं भू धातुः तस्य लट्लकाररूपं भावयामि। द्वादिगणे भूगणस्य धातुः तत्र भिन्नं भवति, भवामि इति भवति। अत्र भावयति इत्येव तस्य लट्लकाररूपं भावयामि इत्युक्ते चिन्तयामि। महोदय, कथं जानीमः भावयति इति? अहम् अनन्तरं वक्ष्यामि। तस्मिन् विषये वयं चर्चां करिष्यामः। इदानीं जानन्तु, भावयामि इत्युक्ते चुरादिगणस्य धातुः इत्युक्ते चिन्तयामि इति अर्थः। अहं भावयामि रघुरामम् इत्युक्ते अहं रघुरामं चिन्तयामि इति अर्थः। द्वादिगणस्य धातुः न, तत्र निजन्तरूपं न, लट्लकाररूपम् एव, अतः चिन्तयामि इति अर्थः। धन्यवादः महोदय। चिन्ता मास्तु भगिनि। अस्तु, इदानीं वयं किं दृष्टवन्तः? एकनिमिषम्। अतः भूधातु न किञ्चित् स्लैड् मध्ये किञ्चित् क्लेशः अस्ति। एकनिमिषम्, अहम् एकवारं पुनः इदानीं स्टाप् एव करोमि शेरिङ्ग्। एतद् मम स्लैड् नास्ति, तत्र किमपि क्लेशः अस्ति। अस्तु, नूतन स्लैड् एव अहम् उद्घाटयामि। क्षम्यताम्। अतः कृ धातु तत्र किं भवति? ककारः योगः ऋकारः, ऋकारः स्थाने आर् इति आदेशः भवति। तत्र किमपि एचोयवायवः तस्य अवकाशः एव नास्ति। अतः सरलः, केवलं वृद्धिकार्यं भवति। अतः ऋकारस्य स्थाने आर् इति वृद्धिः आदेशः भवति। तत्रापि तादृशमेव, का योगः इ, योगः अकारः, योगः ति, अतः तत्रापि गुणः भवति। सर्वदा निच् प्रत्ययः तत् लट्लकाररूपं तस्मिन् समये तस्य गुणः भवति, निच् प्रत्ययस्य गुणः भवति। लट्लकारः स्वीकर्तुं समये निच् प्रत्ययस्य गुणः भवति सर्वदा। अतः इ स्थाने ये आदेशः भवति, ये स्थाने ऐ, तदनन्तरं कारयति। तादृशम् अत्रापि कृ कारि इत्युक्ते कार् योगः अयति,
कारयति तादृशं तृ अपि अत्र ऋकारः अस्ति ऋकारः ऋकारः वा तत्र आर् इति आदेशः भवति अतः कारयति तारि तार्योगः आयति तारयति स्पष्टं वा किमपि संशयः अस्ति वा अभ्यासं कृत्वा आगच्छति प्रथमवारं किञ्चित् भ्रमः भवति किन्तु अभ्यासं कृत्वा आगच्छति सरलः एव अत्र फार्मुला सेम् अत्र किमपि केवलम् अत्र इकारः अस्ति चेत् आ इति भवति उकारः अस्ति चेत् आव् इति भवति ऋकारः अस्ति चेत् आर् इति भवति तावदेव अतः इदानीं दा धातुः तत्र आकारः अस्ति अन्ते अतः पकारस्य आगमः भवति निच् प्रत्यय पूर्वमेव पकारस्य आगमः भवति अतः आप् दापि तत्र दा ये अनन्तरं दापि एतादृशम् आकारस्य स्थाने आप् इति आदेशः भवति यथा इकारः ईकारस्य स्थाने आ इति आदेशः भवति तथा आकारस्य स्थाने आप् इति आदेशः भवति अतः इकारः ईकारः चेत् आय् उकारः ऊकारः चेत् आव् ऋकारः ऋकारः चेत् आर् आकारः अस्ति चेत् आप् तत्र दे इति धातुः अस्ति चेत् यजन्त धातुः ए ऐ ओ औ एतेषु किमपि धातुः अस्ति चेत् तेषां परिवर्तनं भवति आकारः धातवः इति भवति अतः दे तत्रापि तादृशमेव पकारस्य आगमः अतः आप् धापि तत्रापि तादृशमेव महोदय कः भेदः आकारान्त धातुः ओकारान्त दो धातुः द्वयोः वाक्यं दृष्ट्वा एव वयम् अवगन्तुं शक्नुमः ओके आम् वाक्यं दृष्ट्वा एव कः अर्थः दो धातोः अर्थः कः एकवारं दृष्ट्वा एव वदामि अहमपि ओके ओके अस्तु न इदानीमेव वयं पश्यामः अहमपि जानामि दो इत्युक्ते टु कट् टु मो ओके लैक् छिद् दिवादिगणस्य धातुः तस्य रूपं भिन्नः भवति ददाति इति दा धातुः तत्र किन्तु एतस्य रूपं द्यति ओके so this is divadigana so yeah like nrutyati okay अस्तु so that is like chid dhatu arte okay अर्थे चिद् धातुः इव तुक्कट् इति अर्थः किमपि संशयः अस्ति वा न महोदय अस्तु अस्तु धन्यवादः so go is the last one go or go gai धातुः gai singing गायति अस्तु
तदनन्तरं किं भवति? तादृशं तत्रापि दापि इत्युक्ते दाप् योगः आयति, दापयति। धापि इत्युक्ते दाप् योगः आयति। तादृशं सर्वेषु धातुषु आप् इति आयति इति योजयित्वा दापयति, धापयति एतादृशं भवति। तत्र किं भवति? द्यै इति धातुः, तस्य रूपमपि ध्या इति भवति। तदनन्तरं द्यापि, तस्य लट्लकाररूपं किम्? ध्यापयति। ध्यापयति। ध्याप् योगः आयति, ध्यापयति। त्रापि, तत्र त्रापयति। सम्यक्, त्रापयति। अस्तु, इदानीं हलन्त धातौ किं भवति इति पश्यामः। अत्र उपधावर्णः अकारः अस्ति चेत् आ इति भवति, पट् पाट् इति भवति। तदनन्तरं निच् प्रत्ययो योजयित्वा पाटि। तत्रापि तादृशमेव, निच् प्रत्ययः, विकरणप्रत्ययः, तिङ् प्रत्ययः सर्वं योजयित्वा पाठयति इति सिद्ध्यति। पाट् योगः आयति, पाठयति, सरलं फार्मुला। तत्र उपधावर्णः इकारः अस्ति चेत् गुणः भवति, अतः एकारः आदेशः भवति। लिक् स्थाने, ली स्थाने ले आदेशः भवति, लेखि। तत्रापि लिक् योगः आयति, लेखयति। उ स्थाने वो आदेशः भवति, अतः बु बो इति भवति, बोधि। तत्रापि बोध् योगः आयति, बोधयति। ऋ स्थाने अर्, अतः ऋ स्थाने अर् इति आदेशः भवति, कर्ष् कृष् कर्ष् इति भवति। निच् प्रत्यय योजयित्वा कर्षि। तदनन्तरं कर्ष् योगः आयति, कर्षयति। अन्यत्र किमपि न परिवर्तनं भवति, अतः क्रीड् धातुः केवलं निच् प्रत्ययः योजनीयं, क्रीडी इति भवति। क्रीड् योगः आयति, क्रीडयति। महोदय, so कर्षयति इति, so tilling the ground. Okay. फार्मिंग इति अपि अर्थः। फार्मिंग। so कारयति, so okay. स्पष्टं वा? किमपि संशयः अस्ति वा? So एकः प्रश्नः, maybe it's you will tell us in the future, but see, for भविष्यत् काल स्या इति प्रत्ययः अस्ति. So कर्षयति इति the कर्ष धातोः भविष्यत् काल रूपं किं? कर्षयिष्यति। कर्षयिष्यति। ओके। अतः सर्वदा लट्लकाररूपं, निजन्त लट्लकाररूपं स्वीकुर्वन्तु। तत्र मध्ये कर्षयति मध्ये इष् योजयतु, नो चेत् यति पूर्वं इष् योजयतु। ओके ओके। सो कर्षयिष्यति। ओके, अस्तु अस्तु, या सरलमेव, सुलभमेव। अत्र पुनस्मरणं कुर्मः। सो अजन्तदातवः इत्युक्ते एतादृशं भवति। केवलं स्थापनीयम्। अत्र किम् अस्ति इति दृष्ट्वा अत्र इकारः अस्ति वा ईकारः अस्ति वा इति पश्यन्तु। अस्ति चेत् आ इति स्थापयन्तु। तादृशम् उकारः उकारः वा आफ्, ऋकारः ऋकारः वा आर्, आकारः। तदनन्तरं यजन्तदातवः सर्वे अपि आकारः इत्येव तस्य धातुरूपं भवति इति कारणेन तत्रापि आकारः इव एव तत्र आप् इति स्थापनीयम्। आ स्थाने
आप इति स्थापनीयम्। स्मी इत्युक्ते ईक् स्थाने अत्र किं भवति? आय्, अतः स्माय्, स्मायोगः निच् प्रत्ययः स्मायि। एतादृशमेव अन्येषु धातुषु अपि भवति। हलन्तदातवः उपधावर्णः अकारः अस्ति चेत् आ इति भवति। तदनन्तरम् इ उ रु तेषां गुणः भवति ए ओ अर् इति। अन्यत्र किमपि न भवति एव। अत्र काद् इति धातुः अस्ति चेत् कादि, क्रीड् इति अस्ति चेत् क्रीडि, कूज् इति अस्ति चेत् कूजि। स्पष्टं वा? स्पष्टमेव महोदय। अस्तु। अभ्यासवर्गसमये अभ्यास or when we write the answers for questions, we will have doubts, but now it's spashtam. Mahodaya, that creed ekavaram क्रीड् तत्र किमपि परिवर्तनं न भवति। किमर्थम्? अत्र ह्रस्ववर्णः नास्ति, दीर्घ ईकारः अस्ति। उपधावर्णः सर्वदा ह्रस्वः एव अत्र भवितव्यम्। इ उ ऋ अत्र ईकारः अस्ति, अतः तत्र किमपि कार्यं नास्ति एव। अतः क्रीड् योगः इ क्रीडि। अस्तु अस्तु अस्तु। केवलं ह्रस्ववर्णस्य कार्यं भवति, गुणकार्यम्। अत्र कृदन्तरूपाणि तवतु। अत्र धातौ किमपि परिवर्तनं न भवति। अत्र निजन्तधातुरूपं जानन्ति चेत् सरलः भवति। पाटि इति निजन्तधातुः, तत्र केवलं त इत्यस्य प्रत्ययः त योजनीयं, पाटित। तादृशं तवतु इत्यस्य प्रत्ययः तवत्, तत्र पाटि योगः तवत्, पाटि तवत्, पाटि तवत्। अतः केवलं धातु स्वीकुर्वन्तु। धातु स्वीकृत्य तत्र त प्रत्ययः योजनीयं, नो चेत् तवत् प्रत्यय योजनीयं। स्त इति अस्ति, त प्रत्यये क्षम्यताम्, अत्र त इति अस्ति चेत् केवलं त प्रत्ययः योजयतु, तवतु अस्ति चेत् तवत् इति योजयतु। तत्र त्रिषु लिङ्गेषु भवति रूपाणि, अतः पाठितः, पाठिता, पाठितं। तादृशं तवतु रूपे अपि पाठितवान्, पाठितवती, पाठितवत्। अत्र अजन्तधातौ तादृशं हलन्तधातौ अपि अस्ति। तादृशमेव केवलं निजन्तधातु स्वीकुर्वन्तु। तदनन्तरं त प्रत्ययः अस्ति त, अतः चायि योगः त, चायित। तादृशमेव तवतु रूपं तवतेव तस्य प्रत्ययः, अतः चायि योगः तवत्, चायितवत्। स्पष्टं वा? आं महोदय। अस्तु। अत्र पाठयति इति अस्ति, तस्य तुमुन् रूपं किं भवति? यति इति स्थाने इतुं योजयतु। तुम् इति तुमुन् प्रत्ययस्य प्रत्ययः तुम्, किन्तु तस्मात् पूर्वम् इकारः आगच्छति। इडागमः अत्र भवति इति कारणेन तुमुन् रूपे, त्वारूपे, तव्यत् रूपे इडागमः भवति। अतः इ इति भवति। पाठयितुं, पाठयित्वा, पाठयितव्यम्। अतः लट् लकाररूपं, निजन्त लट् लकाररूपं जानन्ति चेत् सरलः भवति।
यति स्थाने पाठयति तत्र यति स्थाने इतुं योजयतु इत्वा इतव्यम् अनियर् इडागमः न भवति अतः यति स्थाने नीयम् इति योजयतु पाठनीयम् तादृशमेव अन्येषु क्रियापदेषु अपि तादृशमेव स्थापयति तत्र यति स्थाने इतुम् अतः स्थापयितुं यति स्थाने इत्वा अतः स्थापयित्वा यति स्थाने तव्यम् अतः स्थापयितव्यम् यति स्थाने इतव्यम् अतः स्थापयितव्यम् अनियर् तत्र केवलं नीयं योजनीयं यति स्थाने नीयं भवति अतः स्थापनीयम् इतुम् इत्वा इतव्यं नीयम् Okay. She's coming over to use it here. I'll tell her. किमपि संशयः अस्ति वा स्पष्टं वा स्पष्टमेव महोदय धन्यवादः इदानीम् अभ्यासं कुर्मः स्पष्टं भवति रुकु महोदये वदति वा आदौ लट् रूपं ज्ञात्वा भवती तुमन् रूपं किं त्वा तव्यत् अनियर् सर्वं वदतु so party ऋजन्त धातु so पाठयत् पाठयतुं no पाठितुं पाठयति पाठयति पाठयितुं पाठयित्वा पाठितव्यं पाठनीयम् एकनिमिषं सम्यक् भगिनि सम्यक् अत्र दोषः अस्ति इत्वा स्थाने इत्बा इति अस्ति एकनिमिषम् अस्तु सम्यक् पाठयति जानन्ति चेत् अन्यानि रूपाणि सरलं भवति पाठयितुं यति स्थाने इतुं यति स्थाने इत्वा यति स्थाने इतव्यं यति स्थाने नीयम् हर्षा भगिनी नमति नम धातु it's not Vishesh Rupani, right? Nam is Vishesh. Vismarati, it's a gam, bram, ram, nam. Gam kim rupam bhavati? Gam for gam kim rupam bhavati? Gami. So gamayati. So namayati. Tumun namayitum. Twa namayitwa. Tavyat namayitavyat. Namayitavyam. Oh, right. Aniyar namaniyam. सम्यक् धन्यवादः धन्यवादः भगिनि प्रशान्त महोदय शृणोति श्रु धातुः उ इति अन्ते अस्ति श्राव्यति श्रावयति श्रावयति श्रावयितुं सम्यक् then it was श्रावित्वा श्रावयित्वा
श्राव श्रावितव्यम, and then श्रावीयम, श्रावणीयम्। श्रावणीयम। ओ अस्तु, धन्यवादः। महोदय, सम्यक्। महोदय, श्रावणीयम or श्रावणीयम? श्रावणीयम्। Okay, so the किं भगिनि? no, यति स्थाने नीयम् इति स्थापयतु। no, the नकारस्य नकारः भवति वा? मम प्रश्नः। श्रावणीयम् और श्रावण। आमां, दोषः अस्ति। आमां, सम्यक्। अहम् अनन्तरं। ओके, अस्तु अस्तु। महोदय एकः सन्देहः। नम धातु लट्लकार अनीयरूपं नमनीयं वा? नमनीयम्। That's for lat, isn't it? Lat रूपं, lat अनीयरूपम् is नमनीयम्. आम्, So तादृशं भवति। लिक् अपि अनिजन्त लट्लकाररूपे अपि लेखनीयं, निजन्त लट्लकाररूपे अपि लेखनीयमेव भवति। ओके, तादृशं वा? सम्यक् भगिनि। धन्यवादः महोदय। अस्तु, श्रावणीयम्। धन्यवादः रुकु महोदय। इदानीं भवती एव पाठितवती महोदय। I think it was not corrected. The last slide, it's still not correct. No, okay, sorry. Then अस्तु, जानाति। राजश्री महोदय। न्या धातु। निट् निजन्त धातु न्यापि। सम्यक्। निजन्त रूपं ज्ञापयति, ज्ञापयितुं, ज्ञापयित्वा, तव्यत् ज्ञापयितव्यं। सम्यक्। ज्ञापनीयम्। सम्यक्। रोहिणी भगिनी। पिबति पाधातुः विशेषधातुः। रूपं निजन्तरूपं पाययति, रैट्? सम्यक्। पाययति, पाययितुं, पाययित्वा, पाययितव्यं। सम्यक्। पायनीयं। सम्यक्। अस्तु, सर्वे अवगतवन्तः इति चिन्तयामि। अतः वयम् अग्रे सरामः। अन्ये स्लैड्स् अस्ति, किन्तु भवत्यः एव अनन्तरं पश्यन्तु। इदानीं नूतनविषयः प्रयोजककर्ता, प्रयोज्यकर्ता इति भवन्ति। निजन्ते अत्र अध्यापकः छात्रेण पत्रं लेखयति। अत्र अध्यापकः प्रयोजककर्ता, छात्रेण प्रयोज्यकर्ता। कर्तृद्वयमस्ति। कर्तृपदम् अत्र द्वयमस्ति। प्रयोजककर्ता इत्युक्ते सः एव प्रेरयति, करोतु इति प्रेरयति। अतः अध्यापकः
किं करोति छात्रं वदति प्रेरयति लेखनार्थं प्रेरयति अतः अध्यापकः किमपि न करोति सः प्रेरयति अतः सः प्रयोजककर्ता प्रथमा विभक्ति एव सर्वदा भवति निजन्तवाक्ये प्रयोजककर्ता सर्वदा प्रथमा विभक्त्यामेव भवति छात्रेण प्रयोजकर्ता छात्रः प्रयोज्यकर्ता इत्युक्ते सः एव वस्तुतः कार्यं करोति लेखनस्य कार्यं सः एव करोति अतः सः प्रयोज्यकर्ता यः प्रेरितः भवति सः प्रयोज्यकर्ता यः प्रेरयति सः प्रयोजककर्ता यः प्रेरितः भवति सः प्रयोज्यकर्ता सर्वदा तृतीया विभक्त्यामेव भवति सदा तृतीया विभक्त्यामेव भवति प्रयोजकर्ता क्रियापदं प्रयोजककर्तारम् एव अनुसरति अत्र अध्यापकः इति अस्ति अतः लेखयति इति अस्ति अध्यापकाः इति अस्ति चेत् लेखयन्ति इति भवति अतः क्रियापदं सर्वदा प्रयोजककर्तारम् एव अनुसरति स्मरन्तु अत्र प्रयोजककर्तारम् एव क्रियापदम् अनुसरति प्रयोजककर्ता केवलं प्रेरणकार्यं करोति वस्तुतः कार्यम् इति प्रयोजककर्ता एव करोति पत्रम् इति कर्मपदम् अतः अध्यापकः प्रथमा विभक्ति भवति क्रियापदं लेखयति अध्यापकः इति एकवचनम् अतः लेखयति इति क्रियापदमपि तम् अनुसरति छात्रेण इति तृतीया विभक्त्यां भवति अत्र पत्रं कर्मपदं तत्र किमपि वाक्ये कर्मपदम् अस्ति चेत् तत्र किमपि परिवर्तनं न आवश्यकं स्वीकृत्य तदेव लिखन्तु किन्तु अत्र अवधेयं त्रयः विषये एव वयं दातव्यम् अध्यापकः प्रयोजककर्ता सर्वदा प्रथमा विभक्त्यां भवति क्रियापदं प्रयोजककर्तारमेव अनुसरति छात्रेण प्रयोजककर्ता सर्वदा तृतीया विभक्त्यामेव भवति तादृशम् उदाहरणं पश्यामः अत्र जनकः सेवकेन तण्डुलं पाचयति इत्युक्ते अर्थः कः जनकः सेवकं प्रेरयति अतः जनकः एव अत्र प्रयोजककर्ता प्रयोजककर्ता जनकः इति एकवचने अस्ति अतः क्रियापदमपि एकवचने एव भवति जनकः अतः पाचयति सेवकः एव तण्डुलं पाचयति सः एव पचनकार्यं करोति अतः सः तृतीया विभक्त्यां भवति तण्डुलम् अत्र किमपि परिवर्तनं न भवति तण्डुलम् एव भवति कर्मपदम् इति कारणेन अत्र त्वम् इति प्रयोजककर्ता अस्ति इति कारणेन क्रियापदं पाचयसि प्रयोजककर्तारम् अनुसरति अतः क्रियापदं पाचयसि तत्र मया इति तृतीया विभक्ति तण्डुलं कर्मपदं द्वितीया एव त्वं मया तण्डुलं पाचयसि इत्यस्य अर्थः कः व्हाट इज द मीनिंग इन इंग्लिश त्वं मया तण्डुलं पाचयसि भवान् मम कृते तण्डुलं पाचयसि Getting food cooked by me. Yeah. तुम मेरे लिए खान तंडुलम इज Rice. Rice. राइट तुम मेरे लिए राइस चावल बनाओ So you cook rice for me. okay You are Tvam maya making me,
You make me Various cook rice. for me, no? For In me. English. Yeah, तुम मेरे लिए होगा. Like, do you speak Hindi, Kritika Mohdaya? किञ्चित् एव अहं जानामि महोदय, अहम् अवगन्तुं शक्नोमि. Okay. अवगन्तुं Okay. शक्नोमि. Okay. Yeah. Like, you cook rice for me. You cook rice for me. Okay. No, not for me, no. It Not is for me. Yeah. By You me. make me cook By me. rice. Maya. By me. Maya. By me. By me. to get rice cooked by me. Yes. Okay. No, it's pachayasi. So you make me cook rice. Ah. You get Okay. rice cooked by me. Okay. You get the rice cooked by me. See, Okay. take the first statement. प्रथमवाक्यं स्वीकुर्वन्तु. जनकः सेवकेन तण्डुलं पाचयति इत्यस्य अर्थः कः? जनकः Getting rice सेवकं cooked by प्रेरयति तण्डुलं पाचयतु इति प्रेरयति. अतः Clarity, what does it means then? This is like it's not like prerna deta hai ya फिर or like like he asked, no, like the Janakah, yeah. like the So the जनकः किं करोति? सः प्रेरयति, सेवकं प्रेरयति पाचयतु इति. So जनकः, the father is making the servant to cook. Cook rice. To cook rice. इदानीं द्वितीयवाक्यं वदतु. Then the father is making the servant to cook the rice. You are making me to cook the rice. Yeah. You are making me to cook the rice. अवगच्छति वा? अतः so you are making me. अत्र मया इति तृतीया विभक्त्याम् अस्ति. अत्र यः तृतीया विभक्त्याम् अस्ति सः एव कार्यं करोति. अतः you so the simple are sentence making. is I'm making rice for you. Like this is. Yeah. No, it is not for. It doesn't mean it is for the Janaka. It could be for the children. We don't know, but Yeah. because you don't go too Yes. far. Just the literal meaning is Janakah. Yeah, निजन्तरूपम् अस्ति इति कारणेन the meaning will be slightly different. Sorry. So you are making me to cook rice. Tvam. Yeah, the servant is yes, making the rice for the Janaka, like more or less, like he's making him make rice for him. No, Yeah, it could be he can be making rice for Janaka or somebody else also. It is just that Janaka is giving the order. Yeah, servant is making the rice per Janaka's order. Yeah. Order. So atra kevalam Janakah prerayati. He is giving the order. Cook rice iti. Okay. So Mahodaya, the prayojya karta vina api sadhuva. प्रयोज्य कर्ता विना अपि साधुवा वा? जनकः तण्डुलं पाचयति. पाचय is already निजन्त रूपम. So is it जनकः तण्डुलं पाचयति इत्युक्ते yeah, he is making somebody to cook rice iti eva artah. Atra kaha iti nasti. Prayojakarta kaha iti nasti. Tatapi sadhu eva. धन्यवादः. Tatapi sadhu eva. Aham tvaya tandulam pachayami. इत्युक्ते aham
त्वं तण्डुलं पाचयितुं प्रेरयामि. So I am making you to cook the rice. I am ordering you. Aham prerayami. Tandulam pachayitu iti prerayami. Atah Prerayami is ordering, yeah? Order, like to order. Prerayami. it can be an order or it can be a request. Request. It depends on what tone you have. Okay. So prerayati ityukte order api samyak eva, request api. Aham kevalam request svikritavati. प्रेरके नास्ति, वयम् इदानीं रिक्वेस्ट् एव कर्तुं शक्नुमः. अस्तु, अहं त्वया तण्डुलं पाचयामि इत्युक्ते ऐ एम् मेकिङ्ग् यू टु कुक् फुड् इति अर्थः. अतः तृतीया विभक्त्यां यः अस्ति सः एव कार्यं करोति. अत्र प्रथमा विभक्त्यां यः अस्ति सः एव प्रेरयति. करोतु इति प्रेरयति. किञ्चित् अभ्यासं कुर्मः. अत्र पश्यन्तु, छात्रः उत्तरं लिखति. अध्यापिका छात्रेण उत्तरं लेखयति. अत्र अध्यापिका इति एकवचने अस्ति, अतः लेखयति. छात्रेण, छात्रः एव वस्तुतः अत्र कार्यं करोति. लेखनार्थम् अध्यापिका तं प्रेरयति. लिखतु इति प्रेरयति अध्यापिका. अतः छात्रः एव कार्यं करोति, अतः छात्रः तृतीया विभक्त्यां भवति. अध्यापिका प्रथमा विभक्ति, क्रियापदम् अध्यापिका इव एकवचने एव भवति. अनुसरति अध्यापिका, अतः लेखयति. छात्रः एव वस्तुतः कार्यं करोति, अतः छात्रः तृतीया विभक्त्यां भवति. उत्तरं किमपि परिवर्तनं न, कर्मपदं तावदेव. अध्यापिकाः अस्ति चेत् लेखयन्ति. छात्रेण एव उत्तरम् एव. अतः क्रियापदं प्रयोजककर्तारम् अनुसरति इति स्मर्तव्यम्. अत्र कः अर्थः? अध्यापिका छात्रेण उत्तरं लेखयति. Adhyapika is writing making the chatra write answer. To write the answer. अध्यापिकाः छात्रेण उत्तरं लेखयन्ति इत्युक्ते 3 plus teachers, more teachers, many several teachers. Student is only one, but many teachers are there. So teachers are making a student to write the answer. So अध्यापिकाः छात्रैः उत्तरं लेखयन्ति अपि वक्तुं शक्नुमः. अग्रिमवाक्यं तादृशमेव. क्षम्यतां महोदय. चिन्ता मास्तु भगिनि. अत्र बहुवचने अस्ति, छात्राः उत्तरं लिखन्ति. अत्र अध्यापिका एकः एव, अतः क्रियापदम् अपि एकवचने लेखयति. किन्तु छात्राः, बहवः छात्राः लिखन्ति. अध्यापिका बहवः छात्रान् प्रेरयति, लिखन्तु, उत्तरं लिखन्तु इति. अतः छात्राभिः, अध्यापिका छात्राभिः उत्तरं लेखयति. The teacher is making the students to write the answer. त्वं छात्राभिः उत्तरं लेखयसि. अर्थः कः? Make the students write answer. You are making the students to write the answer. सम्यक्. अहं छात्राभिः उत्तरं लेखयामि. I am making the students write the answer. स्पष्टं वा? किमपि संशयः अस्ति वा?
Yeah. Sarvada, the padam that's in Prathama Vibhaktya is asti tadeva kriya padasya yojaniya. Anvitah अन्वितव्यम्. अस्तु, सम्यक्. अभ्यासं कुर्मः वा? रुक्महोदये प्रयत्नं करोति वा? अत्र प्रयोजककर्ता एव अत्र अस्ति ब्राकेट् मध्ये. प्रयोज्यकर्ता प्रयोजककर्ता. ओके. प्रयोजककर्ता इत्युक्ते यः प्रेरयति. माता बालकेन तण्डुलं पाचयति. सम्यक्. माता बालकेन तण्डुलं पाचयति. हर्ष महोदय. आम्. अर्चकः पूजां करोति. पिता अर्चकेन पूजां कारयति. सम्यक्. पिता अर्चकेन पूजां कारयति. प्रशान्त महोदय. पुत्रः वस्त्राणि प्रक्षालयति. रजकः पुत्रेण वस्त्राणि प्रक्षालयति. चतुरादिगणस्य धातुः, दशमगणस्य धातुः. अत्र स्वार्थे निच् प्रेरणार्थे निच् किं भवति रूपम्? दशमगणस्य धातुः क्षल्. अत्र दशमगणे स्वार्थे निच्, अत्र स्वार्थे निच् अस्ति, प्रेरणार्थे निच्. रूपं भिन्नः भवति वा नो चेत् समानमेव भवति वा? Saman, like Rupam would be for the Rajika. Like, but then स्वार्थे निच् वा प्रेरणार्थे निच् वा तत्र दशमगणे किमपि भेदः न भवति, अर्थे एव भेदः भवति, किन्तु रूपे भेदः नास्ति. अतः किं भवति निच् रूपम्? प्रक्षालयति. सेम्, प्रक्षालयति एव. वदतु महोदय, सम्पूर्णवाक्यं किम्? रजकः पुत्रेण वस्त्राणि प्रक्षालयति. सम्यक्. राजश्री महोदय. वस्तूनि संगृह्णाति. माला अनुजया वस्तूनि. अत्र उपधावर्णः अकारः अस्ति, ग्रह् धातुः. संग्राहयति. सम्यक्. माला अनुजया वस्तूनि संग्राहयति. रोहिणी महोदय. रोहिणी महोदय भवती अस्ति वा? आं महोदय, I was in mute, sorry. वृद्धः युवकेन फलानि चिनोति. ची धातुः. I don't remember. ची धातुः.
चिन्वयति. Don't. I don't remember, Mahodaya. न आदौ निजन्तधातुरूपं किम् इति वदतु. अत्र डि इति धातुः अस्ति चेत् डायि इति भवति. तादृशं चि चायि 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 नोति then निजन्तरूपं किं भवति? लट्लकाररूपं चाययति. चायि अत्र चायोगः अयति चाययति. चाययति. ओके. सम्पूर्णवाक्यं वदतु. वृद्धः युवकेन फलानि चाययति. सम्यक् महोदय, महोदय, I have to leave bit earlier. अस्तु भगिनि. धन्यवादः. धन्यवादः. रुकु महोदय. अस्तु महोदय. तक्षकः विग्रहं निर्माति. अग्रजः तक्षकेन विग्रहं निर्माययति. अत्र किमर्थं निर्माययति? माति इति मा धातुः. मा आकारान्त धातुः अस्ति चेत् अत्र कस्य आपि निर्मापयति. निर्मापयति. सम्यक्. अग्रजः तक्षकेन विग्रहं निर्मापयति. हर्ष महोदय. सेवकः भारं वहति. गृहिणी सेवकेन भारं वाहयति. सम्यक्. गृहिणी सेवकेन भारं वाहयति. तावदेव. अस्तु. अत्र अध्यापकः छात्रं पाठं पाठयति. अध्यापकः छात्रेण पत्रं लेखयति. She has to sign some papers. वाक्ये Let her go until she calls me. Okay? वाक्ये प्रयोजकर्तुः छात्रं. तत्र द्वितीया विभक्ति दृश्यते. वाक्य प्रयोजकर्तुः छात्रेण तृतीया विभक्तिः दृश्यते. एतावता वयं तृतीया विभक्ति एव दृष्टवन्तः. किन्तु अत्र द्वितीया विभक्ति अस्ति. किमर्थं? प्रयोजकर्तुः क्वचित् समये द्वितीया विभक्त्यामपि भवति. महोदय क्षम्यतां. दृश्यते कङ्कणदोषः इति अहं मन्ये. प्रथमवाक्ये द्वितीयवाक्ये. आं भगिनि. No, yeah. It's okay, no problem. I'm just. अस्तु. धन्यवादः भगिनि. कुत्र तृतीया कुत्र द्वितीया? अत्र प्रयोजकर्तुः द्वितीयायामपि अस्ति तृतीयायामपि अस्ति. कुत्र द्वितीया भवति कुत्र तृतीया भवति? क्रियापदानाम् अर्थं दृष्ट्वा एव वयं वक्तुं शक्नुमः. द्वितीया अत्र भवति वा नो चेत् तृतीया भवति वा इति.
अत्र विशिष्टपञ्चधातूनां निजन्ते प्रयोज्यकर्तुः द्वितीया एव भवति। गत्यर्थकधातवः गमन इत्युक्ते मूव्मेण्ट्, अत्र केवलं गोयिङ्ग् कमिङ्ग् इति न, गत्यर्थक इत्युक्ते मूव्मेण्ट्, एनी कैण्ड् आफ् मूव्मेण्ट्। अतः गच्छति, आगच्छति, याति, प्राप्नोति एतादृशं वाक्ये दृश्यते चेत् तत्र द्वितीया विभक्त्यामेव भवति, प्रयोज्यकर्तुः द्वितीया विभक्त्यामेव भवति। बुद्ध्यर्थकधातवः इत्युक्ते जानाति, बुध्यते, अवगच्छति एतादृशं क्रियापदानि दृश्यते चेत् ते सर्वे अपि बुद्ध्यर्थकः, अतः द्वितीया विभक्त्यामेव भवति प्रयोज्यकर्ता। भोजनार्थकधातवः इत्युक्ते भुङ्क्ते, पिबति, अश्नाति, गसति, ये सर्वे भोजनार्थे अस्ति, अतः ते सर्वे अपि द्वितीया विभक्ति न, एतेषु किमपि क्रियापदं वाक्ये अस्ति चेत् तत्रापि प्रयोज्यकर्ता द्वितीया विभक्त्यामेव भवति। शब्दकर्मकधातवः ध्वनिः किमपि उदाहरणार्थं वेदः, मन्त्रः, श्लोकः, पद्यं, गद्यम् एतादृशपदं दृश्यते चेत्, पठति, शृणोति, अधीते एतादृशं क्रियापदानि दृश्यते चेत् तत्रापि प्रयोज्यकर्तुः द्वितीया विभक्त्यामेव भवति। अकर्मकधातवः अकर्मकधातुः इत्युक्ते किम्? भू, अस्, सच आदयः न कर्मपदं कर्मपदमेव नास्ति। यथा हसति, रोदिति, उपविशति, तिष्ठति, एते सर्वे किमपि एकः क्रियापदमपि वाक्ये दृश्यते चेत् तत्रापि प्रयोज्यकर्ता द्वितीया विभक्त्यामेव भवति। अतः गत्यर्थकधातवः, बुद्ध्यर्थकः, भोजनार्थकः, शब्दकर्मः, अकर्मकधातवः, ये सर्वे किमपि एतेषु किमपि क्रियापदम् अत्र वाक्ये दृश्यते चेत् तत्र प्रयोज्यकर्ता द्वितीया विभक्त्यामेव भवति। अत्र पश्यतु, अध्यापकः छात्रं पाठं पाठयति, पाठयति इति अस्ति, अतः क्रियापदं पाठयति इति अस्ति इति कारणेन अत्र पाठः अपि शब्द ध्वनिः विषयः, किमपि विषयः, वेदः, मन्त्रः, श्लोकः एतादृशं किमपि पदम् अत्र वाक्ये दृश्यते चेत् तत्र द्वितीया विभक्त्यामेव भवति। अतः एव छात्रम् इति अस्ति, प्रयोज्यकर्ता छात्रम्, अध्यापकः छात्रं पाठं पाठयति। एतादृशम् अत्र अपवादः अपि अस्ति। अत्र नयति, आनयति अपि गत्यर्थकधातवः एव, किन्तु तत्र अपवादः अस्ति इति कारणेन द्वयमपि तृतीया विभक्त्यामेव भवति। अतः अन्येषु गत्यर्थकक्रियापदानि भवति चेत् किमपि क्लेशः नास्ति, तत्र सर्वे अपि प्रयोज्यकर्ता तत्र द्वितीया विभक्त्यामेव भवति। केवलं वहति, आनयति, स्वामी सेवकेन घटम् आनयति, अत्र स्वामी सेवकं घटम् आनयति इति दोषः, अत्र तृतीया विभक्ति एव भवति प्रयोज्यकर्ता। अतः स्वामी किमर्थम् अत्र तृतीया विभक्त्यां भवति इत्युक्ते अत्र नयति इति अस्ति, आनयति, आनाययति इति अस्ति, अतः एव
अत्र सूत्रमस्ति सूत्रे आनयति नयति इति अस्ति चेत् प्रयोज्यकर्ता केवलं तृतीयविभक्त्यामेव भवेत् इति अस्ति सूत्रम् अतः नयति आनयति इति वाक्ये दृश्यते चेत् तत्र प्रयोज्यकर्ता तृतीयविभक्त्यां भवति वहति अपि गत्यर्थक धातुः किन्तु अपवादः अतः एव तृतीयायां भवति सः मया भारं वाहयति अत्र सः मां भारम् इति न सः मया भारं वाहयति तादृशम् अत्ति खादति भोजनार्थकधातवः वयं दृष्टवन्तः अत्र भुङ्क्ते अस्ति पिबति अस्ति अश्नाति इति अस्ति गसति इति अस्ति किन्तु खादति नास्ति अतः खादति अत्ति द्वयमपि तृतीयविभक्त्यामेव भवति सः बालकैः अन्नम् आदयति खादयति प्रयोज्यकर्ता तृतीयायाम् अस्ति शब्दायति इत्यपि एक क्रियापदं माता देवदत्तेन शब्दायति तत्रापि देवदत्तेन प्रयोज्यकर्ता तृतीयायाम् अस्ति भक्षयति महोदय शब्दायति इत्युक्ते शब्दं करोति शब्दं ओके then that is a shabda you said the shabda thing will be in the no that is a kriyapadam no see shabdam ityukte tatra vedah तत्तु क्रियापदं नास्ति वेदः मन्त्रः श्लोकः ओके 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 शब्दायति इति क्रियापदम् ओके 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 शब्दायति इति क्रियापदं दृश्यते चेत् तत्र ओके तत्र तृतीयाविभक्त्यां भवति भक्षयति तदपि तत्र तृतीयाविभक्त्यां भवति पितामही बटुना मोदकं भक्षयति तत्रापि किञ्चित् विषयः अस्ति किन्तु इदानीम् अहं न वदामि अभ्यासवर्गं वयं कुर्मः वा कदा अभ्यासवर्गः भविष्यति मङ्गलवासरे अस्तु तस्मिन् समये अहमपि आगमिष्यामि आम् ओ महोदय भवती लीड् करोतु किञ्चित् अभ्यासकम् आवश्यकम् एतस्मिन् विषये अतः अहम् आगमिष्यामि इदानीं समयः नास्ति अतः एव अहं मङ्गलवासरे आगमिष्यामि इदानीं केवलं जानन्तु अतः भक्षयति अत्र तृतीयाविभक्त्यां भवति अत्र हिंसविषयः अहिंसविषयः इति अस्ति भक्षणविषये हिंस इत्युक्ते बिडालः मूषकं भक्षति इति चिन्तयतु तत्र बिडालः मूषकस्य हिंसा करोति तस्मिन् समये द्वितीयाविभक्त्यां भवति अहिंसा अस्ति चेत् तृतीयाविभक्त्यां भवति तस्मिन् विषये वयं पुनः अनन्तरं चर्चां कुर्मः अभ्यासवर्गे किन्तु इदानीं जानन्तु अत्र तृतीयाविभक्त्याम् अस्ति किमर्थं चेत् अहिंसाकारणेन अत्र केवलं अत्र पितामही बटुना मोदकं भक्षयति अत्र किमपि हिंसाकार्यं नास्ति अतः तृतीयाविभक्त्यां भवति बटुना इति पश्यति इति धातुः पश्यति इति क्रियापदं दृश्यते अपि तदपि द्वितीयाविभक्त्यामेव भवति अत्र अपवादः पश्यन्तु केचन क्रियापदानि तृतीया इति अस्ति अत्र पश्यति इति द्वितीयायां भवति अतः अत्र किञ्चित् अभ्यासं कृत्वा एव वयं स्मर्तुं शक्नुमः इदानीं केवलं स्लैड् मध्ये एतत् सर्वं पश्यन्तु जानन्तु अत्र जल्पति इत्यपि अस्ति तत्र एकनिमिषम्
जल्पति इति अस्ति, तदपि भवति चेत् वाक्ये भवति चेत् द्वितीया विभक्त्यामेव भवति प्रयोज्यकर्ता। अतः तृतीया अस्ति, द्वितीया अस्ति, अपवादः अपि अस्ति। चिन्ता मास्तु, अभ्यासं कृत्वा सम्यक् सर्वे अवगच्छन्ति। इदानीं स्थगयामः वा? एकक्षणं महोदय। जल्प्यति इत्युक्ते कः अर्थः? चाटिङ्ग् तादृशम्। ओके, या अस्तु, स्थगयामः। कोऽपि मङ्गलश्लोकं वदति वा? आम्। ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ॐ शान्ति शान्ति शान्तिः। हरि ओम। नमो गुरुभ्यो नमः। धन्यवादः महोदय। धन्यवादः। धन्यवादः महोदय। धन्यवादः महोदय। धन्यवादः।